Your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम् यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणं कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदां भोजपरिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लादनारद पराशर पुण्डरीक व्यासम्बरीश शुकशौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदा यथा विनिमयः यत्र त्रिसर्गो मृषा आम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं
देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। यस्य भगवताख्या सर्वेषां भक्तिदानृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम। तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः। शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो महीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to them. Pranams to all the Mahatmas in tonight's Bhagavad session. Today, we will be completing our chapter 8 and may not start at chapter 9. And we will directly start today with the most awaited, our first stuti, Kunti Stuti, a very beautiful one. And we'll revel in that. And if we have time, we will repeat the stuti instead of going ahead with the 9th chapter, because after today, we'll meet only in July. So we don't want to start that chapter. We'll get that in a continuation because in that chapter, Bhishma Stuti will come. So there are going to be various lovely stutis which we need to rejoice. So before going on a break, we'll do Kunti Stuti and revel on that. Okay. So volunteers as usual, raise hands. Like that is. This is not going to be the same tune as we were learning so far. It's going to be a little different. कुन्त्युवाच कुन्त्युवाच नमस्ये पुरुषं त्वाद्यम् नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् ईश्वरं प्रकृतेः परम्. I'm going back to the same tunes, just let me get it
We'll go like Namasye. We'll start at that tone. Namasye Purusham Tvadyam नमस्ये पुरुषं त्वाद्यं त्वाद्यम् ईश्वरं प्रकृतेः परम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानां अलक्ष्यं सर्वभूतानां अलक्ष्यं सर्वभूतानाम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् अन्तर्बहिरवस्थितम् नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् नमस्ये पुरुषं त्वाद्यम् Am I okay? नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्. I don't know if I've changed it. Now I got अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् नमस्ये पुरुषं त्वाम् no नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् अन्तर्बहिरवस्थितम् नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् Right. नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम्. I think the last bit didn't come. Antarbahiravastitam. Yes. Okay. It will come slowly. अन्तर्बहिरवस्थितम्. It will No. slowly come. Little different. Doesn't matter. Maya मायाजवनिकाच्छन्नम् Atnyadhokshamajavayam अज्ञाधोक्षजमव्ययम् Avyayam अ- Nalakshase Mudhadrisha न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा नटो नाट्यधरो यथा नटो नाट्यधरो यथा नटो नाट्यधरो यथा no It will come slowly, it will come. मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा
मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा. That last bit is somehow not fitting Yeah, in. doesn't matter. It will come. Maya Javanika Channam Adnyadhokshamajavayam Nalakshyase Moodhadrisha Nato Natyadharo Tatha Paramahamsana तथा परमहंसानां मुनीनामलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कथं पश्येमहि स्त्रियः तथा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः तथा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः. Okay. तथा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः. सचिव जी. कृष्णाय वासुदेवाय कृष्णाय वासुदेवाय देवकीनन्दनाय च देवकीनन्दनाय च नन्दगोपकुमाराय नन्दगोपकुमाराय गोविन्दाय नमो नमः. गोविन्दाय नमो नमः. कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. You want to take it on a higher pitch? Go on a little higher pitch. कृष्णाय just try कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. So this verse, or even with the next verse, we can, when we are doing a stuti, we can say it 3 times. And both this one and the next one, we should mark it as in the importance, the important mantra. It will reflect in our stuti notebook also and in our important mantra also. नमः पङ्कजनाभाय
नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये नमस्ते पङ्कजाङ्घ्रये नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये. So we can chant these 21, 22 both together 3 times or only 21 3 times, depending upon how we want to get the melody of the stuti and how we are offering our namaskaras to Lord Sri Krishna. So 21 and 22, it's like optional to do it 3 times or only 21 3 times, or you can just go ahead with 23rd also. यथा हृषिकेश खलेन देवकी यथा ऋषिकेश खलेन देवकी कंसेन रुद्धाति चिरंशुचार्पिता कंसेन रुद्धाति चिरंशुचार्पिता विमोचिताहं च सहात्मजा विभो विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणा त्वयैव नाथेन मुहुर्विपद्गणात् यथा हृषिकेश खलेन देवकी कंसेन रुद्धाति चिरंशुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणा यथा ऋषिकेश खलेन देवकी कंसेन रुद्धाति चिरंशुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात्. Slowly the tune will come in, and I'm also using my pitch and that tone, but it will come. यथा हृषिकेश खलेन देवकी कंसेन रुद्धाति चिरंशुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणा. There's nobody. Please raise your hands and be ready for the next one. विशान् महाग्नेः पुरुषाददर्शनात् विशान्महाग्ने पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः द्रोणस्य तश्चास्म
द्रौणस्त्रतश्चास्म हरेभिरक्षिताः द्रौण्यस्त्रतश्च द्रौण्यस्त्र द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विशान्महाग्नेः पुरुषाददर्शनात् असत्सभाय विशाल आवनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विशान्महाग्नेः पुरुषाददर्शनात् असत्सभायावनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः द्रौणस्त्र्यतश्चास्म हरेभिरक्षिताः विशान्महाग्नेः पुरुषाददर्शनात् असत्सभायावनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतः द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः यथा करते जी विपदः सन्तु न शश्वत् विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् भवतो दर्शनं यत् स्यात् यस्यात् तो एंडिंग भवतो दर्शनं यत् स्यात् पुनर्भवदर्शनम् Can you repeat that, Varsha ji? अपुनर्भवदर्शनम् भवतो दर्शनं यस्यात् अपुनर्भवदर्शनम् भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनम् विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् पुनर्भवदर्शनम् विपदः सन्तु न शश्वत् तत्र जगद्गुरो तत्र तत्र जगद्गुरो तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनम् विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिः जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् Sorry, your voice is breaking. एधमानमदः पुमान् एधमानमदः पुमान् एधमानमदः पुमान् नैवार्हत्यभिधातुं वै नैवार्हत्यभिधातुं वै नैवार्हत्यभिधातुं वै वामकिञ्चन गोचरम्
त्वामकिञ्चन गोचरम् जन्म. Can you just repeat the tune? I'm not getting the tune. Yeah. Okay. जन्मैश्वर्यश्रितश्रीभिः एधमानमदः पुमान् नैवार्हत्यधिधातुं वै त्वामकिञ्चन गोचरम् जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान्. Can you just get me? I'm not getting the tune. जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् नैवार्हत्यधिधातुं वै त्वामकिञ्चन गोचरम् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् नैवार्हत्यभिधातुं वै. No, the tune is just going somewhere else. Sorry. Doesn't matter. जन्मैश्वर्यश्रुतश्रीभिः जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् एधमानमदः पुमान् नैवार्हत्यधिधातुं वै नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् त्वामकिञ्चन गोचरम्. Go to the next one so that you are okay with doing pada wise. I'll just chant that and we'll go to 27. जन्मैश्वर्यश्रुतश्रीभिः एधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम्. Twamakinchana Gocharam is a different tune, but I don't know, after that first one, I lost this tune. It will come slowly. Then I'll put the recording, then it will come. I think with different pitches and all, my tune has also gone with it. Doesn't matter. Namo Kinchana Vittaya. Namo Kinchana Vittaya. Nivritta Gunavrittaye. Nivritta Gunavrittaye. Atma Ramaya Shantaya. Atma Ramaya Shantaya. Kaivalya Patahe Namaha. कैवल्यपतये नमः. नमो किञ्चन वित्ताय निवृत्त गुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः. नमो किञ्चन वित्ताय निवृत्तगुण. The tune now. निवृत्तगुणवृत्तये. निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः. Good. Not bad at all. It will come slowly. So we'll have 1 month that we'll practice this nicely. We'll write it beautifully. We'll chant it daily.
and we'll fix this. So don't worry. It will come. And I'll put the recording also. Then it will come. The fourth pada ends slightly different, but somehow now it is not there into on my tongue also, and it's looking different also. And this Namo Kinchana Vittaya also mark it as an important one. Namo Kinchana Vittaya Nivritta Gunavrittaye Atma Ramaya Shantaya Kaivalya Pataye Namaha. Please. Did you hearing the tune? I think you'll be scared to lose answer. No problem, even I am making errors. It's okay. Manye tvang kalamīṣānam मन्ये त्वां कालमीशानम् anādinidhanam vibhum अनादिनिधनं विभुम् samancharantam sarvatra समञ्चरन्तं सर्वत्र bhūtānāyanmitah kalihi. भूतानायन्मितः कलिः Just see मन्ये त्वां कालमीशानम् अनादिनिधनं विभुम् समञ्चरन्तं सर्वत्र भूतानायन्मिथः किलः Akilah no, Kalihi. कलिः sorry मन्ये त्वां कालमीशानम् अनादिनिधनं विभुम् समञ्चरन्तं सर्वत्र भूतानावन्मिथः कलिः Nānayanmitah Kalihi. I need to get classes, I realized. Bhutanayanmitah kalihi. I'll just see that both the pada chanting little differently. Give me a minute. We can't hear you, Varshaji. I think she's practicing, Lataji. It's not ready to come only chanting in it. Doesn't matter. It will come later. Manye tvang kalamīṣānam anādinidhanam vibhum samancharantam sarvatra bhūtānāyanmitah kalihi. न वेद कश्चित् भगवंश्चिकीर्षितम् न वेद कश्चित् भगवंश्चिकीर्षितम् अवेहमानस्य नृणां विडम्बनम् तवेहमानस्य नृणां विडम्बनम् विडम्बन न यस्य कश्चित् दयितोऽस्ति कर्हिचित् न यस्य कश्चित् दयितोऽस्ति कर्हिचित् वेश्यश्च यस्मिन् विषमामते नृणाम् वेश्यश्च यस्मिन् विषमामतिर्नृणाम् न वेद कश्चित् भगवंश्चिकीर्षितम् तवेहमानस्य नृणां विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हिचित् वेश्यश्च यस्मिन् विषमामते नृणाम् न वेद कश्चित् भगवंश्चिकीर्षितम्
तवेहमानस्य नृणां विडम्बनम् न यस्य कश्चिद्दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमा मतिर्नृणाम्. It will slowly come, so don't worry. न वेद कश्चित् भगवंश्चिकीर्षितम् तवेहमानस्य नृणां विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमा मतिर्नृणाम् जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् अजस्याकर्तुरात्मनः अजस्याकर्तुरात्मनः तिर्यङ्नृषिषु यादस्सु तिर्यङ्नृषिषु यादस्सु दीर्घ तिर्यङ्नृषिषु यादस्सु. Is it Dirgha? I have only Hraswa in the. There are two that matra rikara two. There's only one. Okay, I'll mark it. तिर्यन्नृषिषु यादिषु यादस्सु तिर्यन्नृषिषु यादस्सु तदत्यन्तविडम्बनम् तदत्यन्तविडम्बनम् जन्म कर्म च विश्वात्मन् अजस्याकर्तुरात्मनः तिर्यङ्नृषिषु यादस्सु तदत्यन्तविडम्बनम् जन्म कर्म च विश्वात्मन् अजस्याकर्तुरात्मनः तिर्यङ्नृषिषु यादस्तु तदन्त्यन्तविडम्बनम् तदत्यन्तविडम्बनम् जन्म कर्म च विश्वात्मन् अजस्याकर्तुरात्मनः तिर्यङ्नृषिषु यादस्सु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसिदाम तावत् गोप्या ददे त्वयि कृतागसिदाम तावद् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् इश्रु दीर्घ वर्षद No, raswara. या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् माक्षम् not to begin it. मात्रं निनीय भयभावनया स्थितस्य सा वक्त्रन्निनीय भयभावनाय वक्त्रन्निनीय भवभावनया स्थितस्य या स्थितस्य सा Did this sa come in the same line? सा स्थितस्य सा वक्त्रन्निनीय भयभावनया स्थितस्य सा मां विमोहयति धीरपि यद्बिभेति मां विमोहयति भीरपि यद्बिभेति गोप्या ददे त्वयि कृतागसिदाम तावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं विनीय भयभावनया स्थितस्य सा
मां विमोहयति धीरपि यद्बिभेति गोप्या ददे त्वयि कृतागसिदामतावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रन्निनीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति. Awesome. Almost there. Yes, both of us are almost there, but both of us are not yet there, but we are getting. गोप्या ददे त्वयि कृतागसिदामतावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रन्निनीय भयभावनया स्थितस्य सा मां विमोहयति धीरपि यद्बिभेति केचिदाहुरजञ्जातम् केचिदाहुरजञ्जातम् पुण्यश्लोकस्य कीर्तये पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाह्ये यदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् मलयस्येव चन्दनम् केचिदाहुरजञ्जातम् पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाह्ये मालयस्येव चन्दनम् केचिदाहुरजञ्जातम् पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् केचिदाहुरजञ्जातम् पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाह्ये मालयस्येव चन्दनम् चन्दनम् ट्यून् इस् गोइङ्ग् अपरे वसुदेवस्य अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय द्वित्वस्य क्षेम अजस्त्वमस्य क्षेमाय क्षेमाय वधाय च सुरद्विषाम् वधाय च सुरद्विषाम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान् भारावतारणायान्ये भुवो नावैवो दधौ भुवो नाव इवो दधौ सीदत्या भूरि भारेण
सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः जातो ह्यात्मभुवार्थितः हारावतारणायान् भुवो नावैवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भारावातारणायान्ये भ्रुवो नाव इवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः हारावतारणायान्ये भुवो नावैवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः हदेस्मिन् क्लिश्यमानाना भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि श्रवणस्मरणार्हाणि करिष्यन्निति केचन करिष्यन्निति केचन करिष्यन्निति केचन करिष्यन्निति केचन भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन. K is only dirgha over there. So we have to come and hold that longer to get the tune complete. भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन Very good. भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः स्मरन्ति स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकम् त एव पश्यन्त्यचिरेण तावकम् अवप्रवाहो परमं पदाम्बुजम् भवप्रवाहो परमं पदाम्बुजम् शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकम् भवप्रवाहो परमं पदाम्बुजम् शृण्वन्ति गायन्ति गृह्णन्त्यभीक्षणः अभीक्ष्णशः शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकम्
भवत्प्रवाहो परमं पदाम्बुजम् शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकम् भवप्रवाहो परमं पदाम्बुजम् अप्यद्यनस्त्वं स्वकृते हितप्रभो अप्यद्यनस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः जिहाससि स्वित्सुहृदोऽनुजीविनः हृदो येषां न चान्यद्भवतः पदाम्बुजा येषान्न चान्यद्भवतः पदाम्बुजात् परायणौ राजसुयोजितां हसाम् परायणौ राज I didn't hear the last bit. अप् Parayana. परायणौ राजसुयोजितां हसा Hmm. परायणौ राजसुयोजितां हसाम् Hmm. You got a call? अप्यद्यनास्त्वं स्वकृते हितप्रभो जिहाससि सुहृदोऽनुजीविनः येषान्न चान्यद्भवतः पदाम्बुजात् परायणौ राजसुयोजितां हसाम् अप्यद्यनस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् परायणौ राजसुयोजितां हसाम् केवयन्नामरूपाभ्याम् केवयन्नामरूपाभ्याम् यदुभिः सह पाण्डवाः यदुभिः सह पाण्डवाः भवतो दर्शनैर्हि भवतो दर्शनैर्हि ऋषिकाणामिवेशितुः ऋषिकाणामिवेशितुः केवयन्नामरूपाभ्याम् यदुभिः सह पाण्डवाः भवतो दर्शनैर्हि ऋषिकाणामिवेशितुः केवयन्नामरूपाभ्याम् यदुभिः सह पाण्डवाः भवतो दर्शनैर्हि ऋषिकाणामिवेशितुः नेयं शोभिष्यते तत्र नेयं शोभिष्यते तत्र यथेदानीं गदाधर यथेदानीं गदाधर त्वत्पदैरङ्किता भाति त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः नेयं शोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भक्ति अंकिता भाति. Did you say bhakti? I didn't realize that. Even I didn't tell. Okay. So you start from नेयं
नेयंशोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः। नेयं शोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः। इमे जनपदा स्मृद्धाः इमे जनपदा स्मृद्धाः सुपक्वौषधिवीरुधः सुपक्वौषधिवीरुधः वनाद्रीनद्युदन्वन्तः वनाद्रिनद्युदन्वन्तः ये धन्ते तव वीक्षितैः। ह्येधन्ते तव वीक्षितैः। इमे जनपदा स्मृद्धाः सुपक्वौषधिवीरुधः वनाद्रिनद्युदन्वन्तः ह्येधन्ते तव वीक्षितैः। इमे जनपदा स्मृद्धाः सुपक्वौषधिवीरुधः वनाद्रिनद्युदन्वन्तः ये धन्ते तव वीक्षितैः। अथ विश्वात्मन् अथ विश्वात्मन् विश्वमूर्ते स्वकेषु मे विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णिषु दृढं पाण्डुषु विष्णुषु वृष्णि अथ वृष्णिषु दृढं पाण्डुषु वृष्णिषु अथ विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु विष्णुषु दृढं पाण्डुषु वृष्णिषु अथ विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णिषु त्वयि मेनन्यविषया मतिर्मधुपते सकृत् मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा प्रतिमुद्वहता दद्धा गङ्गे वौघमुदन्वति गङ्गेवौघमुदन्वति त्वयि मेनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा गङ्गेवौघमुदन्वति त्वयि मेनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा गङ्गे वौघमुदन्वति श्रीकृष्ण कृष्ण सख वृषभावनित्र वृष we have that is
Saptashruti. Shri Krishna Krishna Sakha Vrishnu Vrishnu. Wow. Vrishnurusha. Okay, Nrushabha is it? Okay. Shri Krishna Krishna Sakha Vrishnurshabhavanidrug Rajanya Vamshadahananapavargavirya Rajanyavamshadahananapavargavirya Govinda Godvija Haravatara Govinda Godvija Surarti Haravatara Yogeshwara Guru Bhagavan Namaste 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 Shri Krishna Krishna Sakha Vrishnu Shri Krishna Krishna Sakha Vrishnurshabhavanidrug Rajanyavamshadahananapavargavirya Govinda Godvija Surarti Haravatara Yogeshwara Guru Bhagavan Namaste Yogeshwara Guru Bhagavan Namaste Yogeshwara Guru Bhagavan Namaste Shri Krishna Krishna Sakha Vrishabhavanidhak Rajanya Vamshadahananapavargavirya Govinda Godvija Haravatara Yogeshwara Guru Bhagavam Namaste Yogeshwara Guru Bhagavan Namaste Yogeshwara Guru Bhagavan Namaste Om Namo Bhagavate Vasudevaya Sada Om Namo Sarvatra Govinda Nama Sankirtanam Govinda Govinda. Okay, little bit different, but we will all be there. So I post the recording. Okay. Though the time is up, we will quickly do the last bit. So Lataji, you can come. I saw your hand raised, but I thought Lakshmi ji has caught the rhythm. So I thought as much. That's why I put down my hand. So then first the hand was not there, but then later on when it came, I thought, okay, anyway, she has started yet. Okay, so we'll go back to our older tune. Which part, from where are we chanting? Truta Uvacha. The next, the last few verses are there to Okay. finish Oh, the you're chapter. finishing off the, okay, right. What happened there? I'm still in the Kunti Stuti to switch over. It will go on. Yeah, where? I don't know whether the tune, I think we... The Kunti Uvacha has just swept one moment. So I'm going to go back to any of the audios that to switch over of my last Bhagavatam. Any tune will be fine. पृथयेर्कङ्कलपदैः Kilodayah. No, because I'm getting into that.
मन्दञ्जहास वैकुण्ठः मोहयन्निव मायया. Is that the tune? Yes. Mayaya, when you said, then I got. Prithayethang kalapadaihi. पृथयेथं कलपदैः Parinutakhilodayaha. परिणुताखिलोदयः Mandanjahasa vaikunthah. मन्दञ्जहास वैकुण्ठः Mohayanniva mayaya. मोहयन्निव मायया. Tambadhamityupamantria. ताम्बाढमित्युपामन्त्र्य Pravisya gajasahvayam. प्रविश्य गजसाह्वयम्. Striyascha svapurai yasyan. स्त्रियश्च स्वपुरं यास्यन् Premna radhnya nivaritaha. प्रेम्णा राज्ञा निवारितः. Vyasadyairishvare hadyehi. व्यासाद्यैरीश्वरेहाज्ञैः Krishnenadbhutakarmana. कृष्णेनाद्भुतकर्मणा Prabodhitopitihasaihi. प्रबोधितोऽपीतिहासैः Na buddhyata shucharpitaha. नाबुध्यत शुचार्पितः. Maharaja dharmasutaha. आह राजा धर्मसुतः Chintayan suhridam vadham. चिन्तयन् सुहृदां वधम्. Prakrutenatmana vipraha. प्राकृतेनात्मना विप्राः Nehamohavashangataha. स्नेहमोहवशङ्गतः. Aho me pashyatඥानम्. अहो मे पश्यता ज्ञानम्. Pradirudhan duratmanaha. हृदि रूढं दुरात्मनः. Parakyasयैव dehasya. पारक्यस्यैव देहस्य Bahyo me क्षौहिणीर्हताः. बह्व्यो मे- बह्व्यो मे क्षौहिणीर्हताः. Aladvijasuranmitra pitrubhratrugurudruhaha. Oh, it's in one go, is it? Yes. बालद्विजः सुहृन्मित्र पितृभ्रातृगुरुद्रुहः रमेस्यान्निरयान् मोक्षः ह्यपि वर्षायुतायुतैः. न मे स्यान्निरयान् मोक्षः ह्यपि वर्षायुतायुतैः. नैनो राज्ञः प्रजा भर्तुः. नैनो राज्ञः प्रजा भर्तुः धर्मयुद्धे बधो द्विषाम्. धर्मयुद्धे वधो द्विषाम्. इति मे न तु बोधाय. इति मे न तु बोधाय कल्पते शासनौ वचः. कल्पते शासनं वचः. स्त्रीणां मद्धतबन्धूनां. स्त्रीणां मद्धतबन्धूनां द्रोहो योऽसाविहोत्थितः. द्रोहो यौसा विहोत्थितः. कर्मभिर्गृहमेधीयैः. कर्मभिर्गृहमेधीहैः मेधीयैः. कर्मभिर्गृहमेधीयैः नाहं कल्पो व्यपोहितुम्. नाहं कल्पो व्यपोहितुम् यथा पङ्केन पङ्काम्भः.
यथा पङ्केन पङ्काम्भः सुरया वासुराकृतम् सुरया वासुराकृतम् हत्यां तथैवैकाम् भूतहत्यां तथैवैकाम् न यज्ञैर्मार्ष्टुमर्हति न यज्ञैर्मार्ष्टुमर्हति ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् पारमहंस्यां संहितायां प्रथमस्कन्धे प्रथमस्कन्धे कुन्तिस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः हरिः ओम् कुन्तीस्तुतिर्युधिष्ठिरानुतापो युधिष्ठिर नामाष्टम pardon युधिष्ठिरा not युधिष्ठिरा oh yeah कुन्तीस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः कुन्तीस्तुतिर्युधिष्ठिरानु युधिष्ठि all short कुन्तीस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः हरिः ओम् कुन्तीस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः हरिः ओम्. You want me to say the whole thing? Or is there time? I think there's it's 9, 10, 16. Yeah, so I think I'll just chant and then I'll end it. Because for Singapore, it's too late for daily Gita, then it goes, and it's bigger chapters. Sutauvaच हृथयेत्थङ्कलपदैः परिणूताखिलोदयः मन्दञ्जहास वैकुण्ठः मोहयन्निव मायया तां बाढमित्युपामन्त्र्य प्रविश्य गजसाह्वयम् स्त्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरेहाज्ञैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासैः नाबुध्यत शुचार्पितः आह राजा धर्मसुतः चिन्तयन् सुहृदां वधम् प्राकृतेनात्मना विप्राः स्नेहमोहवशं गतः अहो मे पश्यताज्ञानम् हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बह्यो मे क्षौहिणीर्हताः बालद्विजसुरन्मित्रपितृभ्रातृगुरुद्रुहः न मे स्यान्निरयान् मोक्षः ह्यपि वर्षायुतायुतैः नैनो राज्ञः प्रजा भर्तुः धर्मयुद्धे बधो द्विषा इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणामद्धत बन्धूनां द्रोहो योऽसा विहोत्थितः कर्मभिर्गृहमेधीयैः नाहं कल्पो व्यपोहितुं यथा पङ्केन पङ्काम्भः सुरया वासुराकृतं भूतहत्यां तथैवैका न यज्ञैर्मार्ष्टुमर्हति ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कुन्तीस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः हरिः ओम् सदा सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते. With his Kripa, we have completed the Kunti Stuti and this chapter, but we have not read the meanings today. So, this holiday we will use to read a verse, read the meaning of both the Kunti Stuti and then last Sutta Uvacha as well. I'll post the recording of the whole Kunti Stuti so that for practice it will be easy.
And instead, if you want still verse by verse, then I can post that also. So that this holiday we will complete all our backlogs and all. And also I'll have to give you from beginning the important verses again, which we had marked, but probably all may have not marked, so that we can write down that in other notebook, the important verses. Some of them came in the Mahatmyam, and then some from the chapter 1 onwards, all those opening shlokas and all, we need to write those first, and then write Kunti Stuti as our first Stuti. And then if you still have time, you can copy Bhishma Stuti and come and give the reference for the next thing. So there's a lot of homework. Those who are in Gita class, Sandhi class, they have got so much. Now Bhagavad class has got so much. Too much homework. It's going to be difficult to finish. Bhagavad homework is very little. These are just Little, few verses. but I know. But Sandhi homework, it appears too much because we have to undergo 700 verses. But when you pick one, no, then the chapter is coming. But still, we have to refer back. At least for me, every time I'm doing, again, I'm forgetting. So I go back you to the have notes. 3 pages. Swara Sandhi on yeah. one page. Visarga Sandhi on one page. Yeah. Vyanjana Sandhi on. Yeah, I have it. And then pick a word on every verse. So in a day, a chapter will finish, no doubt. Next day is for the extra thing. Next day is for the extras if you want to do your extra sandhis and all. How many sandhis do, whether 10 or 5, it is immaterial. If anything is balanced, you feel, then you have got a buffer a day as well. So 1.1, Mandavaha, Pandavascha. 1.2, 1.3, only word, you don't have to write the verse. Only one sandhi, one sandhi. Yeah, what will happen, I'll tell you, you will undergo those many names so many times. So that will confirm. But if we don't open the book in the holiday, July, I will have to teach again. It will be forgotten. I can write it and give. There will be no clue of anything. So it is like that. If we don't do it, it will go. Those who study also forget. So then for us, we have done so much. Anyway, let's go for the daily Gita. Yes. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Om, everyone. Thank you for joining. Hari Om. Hari Om. Thank you, Varshaji. Hari Om. Hari Om ji. Hari Om. Thank you. Hari Om. Hari Om ji. Hari Om, Varshaji. Hari Om ji.